पिहू राइम्स। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषां परमं भवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणं एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं
मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम्
पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं
पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं
एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं
पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सौपपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं
सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं
पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो
सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेषाम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं
नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणम् नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं
नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं
पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सवसाहुणम् एषो पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो
पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पंचणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशम् परमं भवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं
एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषु पञ्चणमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं
पणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चणमुक्कारो सर्वपावपणासनो मङ्गलानं च सर्वेशिम् परमं भवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम्
पंचनमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो अयरियाणं नमो वज्रायाणं नमो रोहि सर्वसाहुणम् एषो पञ्चनमुक्कारो सौभपावपणासनो मङ्गलानं च सवेशिम् परमं हवै मङ्गलम् Please like, share and subscribe.